कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। हरिवंशे हरिवंशमहापुराणे द्वितीयोऽध्यायः। वैशम्पायन उवाच, ससृष्टासु प्रजास्वेवम् आपवो वै प्रजापतिः, देभे वै पुरुषः पत्नीम् शतरूपा मयोनिजाम्। आपवस्य महिम्ना तु दिवमावृत्य तिष्ठतः, धर्मेणैव महाराजा शतरूपा व्यजायत। सा तु वर्षायुतं तप्त्वा तपः परमादुश्चरम्, भर्तारं दीप्ततमसं तपसं पुरुषं प्रत्यपद्यत। सवै स्वायम्भुवस्ताता पुरुषो मनुरुच्यते, तस्यैकसप्ततियुगं मन्वन्तरमिहोच्यते। वैराजात् पुरुषाद्वीरं शतरूपा व्यजायत, प्रियव्रतोत्तानपादौ वीरात् काम्या व्यजायत। काम्या नाम महाबाहो कर्दमस्य प्रजापतेः, काम्या पुत्रास्तु चत्वारः सम्राट् कुक्षिर्विराट् प्रभुः। प्रियव्रतं समासाद्या पतिं सा सुशिवे सुतान्, उत्तानपादं जग्राह पुत्रमत्रिः प्रजापतिः। उत्तानपादाच्चतुरः सूनृता जनयत् सुतान्, धर्मस्य कन्या सुश्रोणी सूनृता नाम विश्रुता। उत्पन्ना वाजिमेधेन ध्रुवस्य जननी शुभा, ध्रुवं च कीर्तिमन्तं च शिवं शान्तमयस्पतिं, शिवं शान्तमयस्पतिम् उत्तानपादो जनयत् सूनृतायां प्रजापतिः। ध्रुवो वर्षसहस्राणि त्रीणि दिव्यानि भारत, तपस्तेपे महाराजा पार्थयन् प्रार्थयन् सुमहद्यशः। तस्मै ब्रह्मा ददौ प्रीतः स्थानमप्रतिमं भुवि, अचलं चैव पुरतः सप्तर्षीणां प्रजापतिः। तस्यातिमात्रां वृद्धिं च महिमानं निरीक्ष्य च देवासुराणामाचार्यः श्लोकमप्युसनाजगौ, अहोश्च तपसो वीर्यमहो श्रुतमहो बलम्। यदेनं पुरतः कृत्वा ध्रुवं सप्तर्षयस्थिताः, तस्माच्छ्लिष्टं च भव्यं च ध्रुवाच्छम्भुर्व्यजायत। सृष्टेराधत्तसुच्छाया पञ्चपुत्रानकल्मषान्, रिपुं रिपुञ्जयं पुण्यं वृकलं वृकतेजसं। रिपोराधत्त बृहती चाक्षुषं सर्वतेजसम्, अजीजनत्पुष्करिण्यां वीरिण्यां चाक्षुषो मनुं। प्रजापतेरात्मजाया मरण्यस्य महात्मनः, मनोरजायन्तदश नड्वलायां महोजसः। कन्यायाम् अभवच्छ्रेष्ठा वैराजस्य प्रजापतेः, पुरुः पुरुः सतज्युम्नस्तपस्वी सत्यवान् कविः। अग्निष्टुदति रात्रश्च सुज्युम्नश्चेति तेन वा, अभिमन्युश्च दशमो नड्वलाया सुता स्मृताः। ऊरोरजनयत्पुत्रान् षडाग्रेयी महाप्रभान्, अङ्गं सुमनसं ख्यातिं क्रतुमङ्गिरसं गयम्। अङ्गात् सुनीधापत्यं वेनमेकमजायत, अपचारात्तु वेनस्य प्रकोपः सुमहानभूत्। प्रजार्धमृषयो यस्य मर्मन्धुर्दक्षिणं करं, वेनस्य पाणौ मथिते बभूव मुनिभिः पृथुः। तं दृष्ट्वा ऋषयः प्राहुरेष वै मुदिताः प्रजाः, करिष्यति महातेज यशश्च प्राप्स्यते महत्। सधन्वी कवची खड्गी तेजसा निर्दहन् निवा, पृथुर्वैन्यस्तदा चेमां रक्ष क्षत्रपूर्वजः।
राजसूयाभिषिक्तानामाद्यः स वसुधाधिपः तस्माच्चैव समुत्पन्नौ रिपुणौ सोतमागधौ तेनेयं गौर्महाराजा दुग्धासस्यानि भारत प्रजानां वृत्तिकामेन देवैः सर्षिगणैः सह पितृभिर्दानवैश्चैव गन्धर्वैः साप्सरोगणैः सर्पैः पुण्यजनैश्चैव वीरुद्धिः पर्वतैस्तथा तेषु तेषु च पात्रेषु दुह्यमाना वसुन्धरा प्रादद्येथेप्सितं यथेप्सितं क्षीरं तेन प्राणानधारयन् प्रादद्यथेप्सितं क्षीरं तेन प्राणानधारयन् पृथुपुत्रौ च धर्मज्ञौ जज्ञातेन्दर्द्विपालितौ शिखण्डिनी हविर्धानम् अन्तर्धानाद्विजायत हविर्धानात् षडाग्रेयी दिशणा जनयत्सुतान् प्राचीनबर्हिषं शुक्लं गयं कृष्णं व्रजाजिनौ प्राचीनबर्हि भगवान् महानासीत् प्रजापतिः हविर्धानान् महाराज येन संवर्धिताः प्रजाः प्राचीनाग्राकुशस्तस्य पृथिव्यां जनमेजया प्राचीनबर्हिर्भगवान् पृथिवीतलचारिणः समुद्रतनया यान्तु कृतदारो भवत्प्रभुः महतस्तपसः पारे सवर्णायां महीपतिः सवर्णाधत्तसामुद्री दश प्राचीनबर्हिषः सर्वे प्राचेतसो नाम धनुर्वेदस्य पारगाः अपृथग्धर्मचरणास्तेतप्यन्तमहत्तपः दशवर्षसहस्राणि समुद्रसलिलेशयाः तपश्चरत्सु पृथिवीं प्रचेतस्सु महीरुहाः अरक्ष्यमाणामावव्रुः बभूवाधप्रजाक्षयः नाशकान्मारुतो वातुं वृतं खमभवद्रुमैः दशवर्षसहस्राणि नशोकुश्चेष्टितुं प्रजाः तदुपसृत्य तपसा युक्ताः सर्वे प्रचेतसः मुखेभ्यो वायुमग्निं च ते सृजन्ताममन्वयः उन्मूलानधतान् कृत्वा वृक्षान् वायुरसोषयत् तानग्निरदहद्घोरम् एवमासीद्द्रुमक्षयः द्रुमक्षयमधो बुद्ध्वा किञ्चिच्चेष्टेषु शाखिषु उपगम्याब्रवीदेतान् राजा सोमः प्रजापतीन् कोपं गच्छत राजानः सर्वे प्राचीनबर्हिषः वृक्षशून्याकृता पृथ्वी साम्येतामग्निमारुतौ रत्नभूता च कन्येयं वृक्षाणां वरवर्णिनि भविष्यं जानता तत्त्वं धृता गर्भेण वै मया मारिषा नाम कन्येयं वृषा वृक्षाणामिति निर्मिता भार्यावोस्तु महाभागाः सोमवंशविवर्धिनि युष्माकं तेजसोर्ध्येन मम चार्ध्येन तेजसः अस्यामुत्पत्स्यते पुत्रो दक्षो नाम प्रजापतिः इमां दग्धभूयिष्ठां युष्मत्तेजोमयेन वै अग्निनाग्निसमो भूयः प्रजा संवर्धयिष्यति ततः सोमस्य वचना जगृहुस्ते प्रचेतसः संहृत्य कोपं वृक्षेभ्यः पत्नीं धर्मेण मारिषां मारिषायां ततस्ते वै मनसा गर्भमादधुः दशभ्यस्तु प्रचेतेभ्यो मारिषायां प्रजापतिः दक्षो जज्ञे महातेजाः सोमस्यां सेन भारत पुत्रानुत्पादयामास सोमवंशविवर्धिनान् अचरांश्चरांश्चैव द्विपदोऽथ चतुष्पदः सदृष्ट्वा मनसा दक्षः यस्यादप्यसृजत् स्त्रियः ददौ सदस धर्माय कस्यपाय त्रयोदश
नक्षत्राख्याददौ प्रभुः तासु देवाः खगानागाः गावोदितिजदानवाः गन्धर्वांसरसश्चैव जज्ञिरेऽन्याश्च जातयः ततः प्रभृतिराजेन्द्र प्रजामैथुनसम्भवाः सङ्कल्पाद्दर्शनात् स्पर्श्यात् पूर्वेषां सृष्टिरुच्यते जनमेजय उवाच देवानां दानवानां च गन्धर्वोरगराक्षसां सम्भवः कथितः पूर्वं दक्षस्य च महात्मनः अङ्गुष्ठाद् ब्रह्मणो जातो दक्षः प्रोक्तस्त्वया नघ वामाङ्गुष्ठात् तथा चैव तस्य पत्नी विजायत कथं प्राचेतसत्त्वं न स पुनर्लेभे महातपाः एतन्मे संशयं विप्र सम्यगाख्यातुमर्हसि दौहित्रश्चैव सोमस्य कथं स्वसुरतां गतः वैशम्पायन उवाच उत्पत्तिश्च निरोधश्च नित्यो भूतेषु पार्थिवा ऋषयोऽत्र न मुह्यन्ति विद्वांसश्चैव ये जनाः युगे युगे भवन्त्येते सर्वे दक्षादयो नृपा पुनश्चैव निरुध्यन्ते विद्वांस्तत्र न मुह्यति ज्येष्ठ्यं कानिष्ठ्यमन्प्येषां पूर्वं नासीज्जनाधिपा तप एव गिरीयोऽभूत् प्रभावश्चैव कारणम् इमां विसृष्टिं दक्षस्य यो विद्यात् सचराचराम् प्रजावानपदुत्तीर्णः स्वर्गलोके महीयते इति श्रीमहाभारते खिलवागे हरिवंशे हरिवंशपर्वणि प्रजासर्गे दक्षोत्पत्तिकथने द्वितीयोऽध्यायः समाप्तः सर्वं श्रीकृष्णार्पणमस्तु ॐ तत्सत्।